श्रीगुरुभ्यो नमः। हरिः ओम्। प्रणम्य चरणाम्बोजयुगलम् प्रणम्य रमणं लक्ष्म्याः पूर्णबोधान् गुरूनपि व्याख्यां तत्त्वविवेकस्य करिष्यामो यथामति। इदानीं परतन्त्रस्य भेदमाह। इदानीं स्वतन्त्रम् अस्वतन्त्रं च द्विविधं प्रमेयं द्विविधं मतम् इति उक्तम्। तत्र स्वतन्त्रत्वं तस्य किं लक्षणम् इति स्वतन्त्रो भगवान् विष्णुः निर्दोषः किल सद्गुणः इति स्वतन्त्रतत्त्वस्य किं स्वरूपम् इति निरूपितम्। इदानीं परतन्त्रस्य निरूपणं क्रियते। किमर्थं द्विविधम् इति तत्र उक्तं? तत्र द्विविधम् इति प्रकारत्वेन तत्र निरूपणं कृतम् इति कारणेन तत्र प्रकारेषु इतोपि अवान्तरविभागाः सन्ति इति ज्ञायते इति उक्तम्। तत्र परतन्त्रेषु पदार्थेषु इतोपि विभागाः के सन्ति इति अत्र निरूप्यते। तत्र मञ्जार्मञ्जर्यं तदेव उक्तं। ननु न केवलं तत्त्वं स्वातन्त्र्यादिना द्विविधं, तत्त्वं स्वतन्त्रम् अस्वतन्त्रम् इति प्रकारेण केवलं तावता एव द्विविधं नास्ति, अपि तु परतन्त्रमपि भावः अभावः इति द्विविधम् ईरितम्। भावः अभावः इति द्विविधम् अस्ति इति निरूप्यते अत्र। तदेव उक्तं द्विविधं परतन्त्रं च भावो भाव इति ईरितः। परतन्त्रं भावः अभावः इति द्विविधम् ईरितः। द्विप्रकारकेण अत्र भावः अभावः इति ईरितः निरूपितः। परन्तु तत्र मन्दारमञ्जर्यमस्ति। इदानीं भावः अभावः इति द्विविधम् ईरितम् इति ईरितशब्दस्य नपुंसकत्वेन भवति 276 मध्ये फस्ट् लैन्। तत्र परतन्त्रं च भावः अभावः इति द्विविधम् ईरितम् इति भवेत् खलु। द्विविधम् इति नपुंसकलिङ्गे अस्ति चेत् ईरितम् इत्यपि नपुंसकलिङ्गे भवेत्। पुल्लिङ्गे किमर्थं निर्देशः कृतः? द्विविधम् ईरितः इति पुल्लिङ्गनिर्देशः कथं? तदेव तत्र उक्तम्। अपि तु परतन्त्रमपि भावः अभावः इति द्विविधम् ईरितम् इति ईरितशब्दस्य नपुंसकत्वेन भाव्यम्। पुल्लिङ्गनिर्देशस्तु कथम् इत्याशङ्क्य तत्र इति आशङ्का भवति चेत् तत्र उक्तमस्ति कथं योजना कर्तव्या इति चेत् तत्र टीकायामस्ति भावः इति ईरितः एकाविध, अभावः इतिश्च अपरा। तत्र कथं निर्देशः अस्ति चेत् अत्र ईरितम् इति अस्ति खलु, नाम ईरितपदं यदस्ति तत् द्विविधम् इत्यनेन अन्वयः न भवति। ईरित इति पदं यदस्ति तत् पदार्थ इति शब्दस्य विशेषणं भवति। तच्च अन्वयः कथं भवति? भावः इति ईरितः ಭಾವಪದಾರ್ಥः ಏಕಾವಿಧ, ಭಾವः ಎಂಬುದಾಗಿ ಹೇಳಲ್ಪಟ್ಟಂತಹ ಭಾವಪದಾರ್ಥವು ಒಂದು ವಿಧ, ಅಭಾವವು ಎಂದು ಹೇಳಲ್ಪಟ್ಟಂತಹ ಅಭಾವ ಪದಾರ್ಥವು ಇನ್ನೊಂದು ವಿಧ. ಈ ರೀತಿಯಾಗಿ ಎರಡು ವಿಧವಾಗಿ ತತ್ವವು ಪರತಂತ್ರ ವಿಭಾಗ ಆಗತ್ತೆ इति अन्वयः। तथा च कथं तत्र श्लोकस्य अन्वयः भवति? भावः इति ईरितः भावपदार्थः एकाविध, अभावः इति ईरितः अभावपदार्थः एकाविध इति परतन्त्रं द्विविधम् इति अन्वयः, श्लोकस्य अन्वयः कर्तव्यः। एतादृशरीत्या करणेन किं कः लाभः इति चेत् एवं च पुल्लिङ्गान्तेन आवृत्तेन ईरितशब्देन भावम् अभावं च विशेषयता आचार्येण तच्च पुल्लिङ्गान्तं कृतम्। इदानीम् ईरितपदं पुल्लिङ्गान्तं कृतं, तस्य कुत्र विशेषणं कृतं? भावपदार्थः अभावपदार्थः इत्यत्र तत्र विशेषणं कृतं। तेन तथा करणेन आचार्येण तयोः
अयं भावः तद्विरुद्धः अयम् अभावः इति परस्परविरुद्धतया लोकागमयोः ईरितत्वेन एतादृशरीत्या एव द्विविध पुल्लिङ्गान्तरीत्या द्विवारं तत्र ईरितशब्दस्य आवर्तीकरणेन तत्र लोके सर्वत्रापि कथं विभागः अस्ति? अयं भावपदार्थः, भावपदार्थस्य विरुद्धः यः भवति सः अयम् अभावपदार्थः इति सर्वत्रापि लोकेष्वपि आगमेष्वपि इत्थमेव विभागः कृतः। यदि एतादृशरीत्या विभागं नाङ्गीकुर्वन्ति चेत् तेषाम् आगमविरोधः भवति इति सूचितं भवति। तेषाम् आगमविरोधः भवति इति सूचितं भवति। तदेव तत्र टीकायामपि अस्ति ईरितग्रहणात्। ईरित इति पदस्य पुल्लिङ्गेन अत्र ग्रहणात् ये भावाभावविभागं नेच्छन्ति, ये तत्र केचन जनाः भावपदार्थः अभावपदार्थ इति विभागं नेच्छन्ति मीमांसकादयः। किमर्थं? ते अभावपदार्थम् अधिकरणस्वरूपम् इति अङ्गीकुर्वन्ति ते। च ये नेच्छन्ति तेषां किं भवति? आगमविरोधः भवति। भवतां तादृशानां कृते दर्शन आगमविरोधः भवति इति सूचयितुं तत्र ईरितशब्दस्य पुल्लिङ्गेन निर्देशः कृतः, अन्यथा नपुंसकलिङ्गेन भाव्यम् इति अभिप्रायः। तथैव किञ्च तत्र अन्यदपि अस्ति। अत्र यदि भवन्तः भावपदार्थः अभावपदार्थः इति विभागं नाङ्गीकुर्वन्ति चेत् तदा तत्र न केवलम् आगमविरोधः, युक्तिविरोधः अपि अस्ति। तदेव तत्र श्रीनिवासतीर्थटीकायाम् अस्ति 276 मध्ये अभावपदार्थम् अङ्गीकृत्य भावपदार्थानुपगमे युक्तिविरोधं च अभावपदार्थम् अङ्गीकृत्य, इदानीं भावपदार्थम् अङ्गीकृत्य अभावपदार्थानङ्गीकारे अथवा अभावपदार्थम् अङ्गीकृत्य भावपदार्थानङ्गीकारे एतादृशरीत्या अनङ्गीकारे विभागानङ्गीकारे तत्र आगमविरोधः सूचितः अस्ति। तथैव इदानीम् एकैकस्य इदानीं निरूपणं क्रियते। यदि अभावपदार्थम् अङ्गीकृत्य भावपदार्थं नाङ्गीकरोति चेत् तदा युक्तिविरोधं भवति। अभावपदार्थम् अङ्गीकरोति परन्तु भावपदार्थं नाङ्गीकरोति। केवलम् अभावपदार्थम् अङ्गीकरोति, भावपदार्थान् सः नाङ्गीकरोति चेत् तदा युक्तिविरोधं भवति। किमिति? किञ्च भाव अनुपगमे अभाव एव न स्यात्। तत्र भाव अनुपगमे, इदानीं भावपदार्थं भवान् नाङ्गीकरोति चेत्, इदानीं भावपदार्थं यदि नाङ्गीकरोति चेत् तदा तत्र निरूपणं कृतं। भावपदार्थं नाङ्गीकरोति चेत् किं भवति इति चेत् किञ्च भाव अनभ्युपगमे अभाव एव न स्यात्, प्रतियोगिनः अभावात्। इदानीम् अहं भावपदार्थं नाङ्गीकरोमि इति वदति चेत् कश्चन, अहं भावपदार्थं नाङ्गीकरोमि इति वदति चेत् तदा अभावपदार्थ एव न स्यात्। अहं भावपदार्थं नाङ्गीकरोमि, केवल अभावपदार्थम् अङ्गीकरोमि इति वक्तुं न शक्नोति सः। किमर्थं? भावपदार्थं नाङ्गीकरोति चेत् अभावपदार्थम् अङ्गीकर्तुमेव न शक्नोति। किमर्थं? प्रतियोगिनः अभावात्। अभावस्य ज्ञानार्थं प्रतियोगिनः अपेक्षा अस्ति। इदानीं घटाभावः इति अस्ति। अत्र अभावस्य प्रतियोगी कः भवति? घटः भवति। घटस्य ज्ञानम् अस्ति चेदेव घटाभावस्य ज्ञानं वक्तुं शक्नुमः। तदेव तत्र श्रीनिवासतीर्थटीकायाम् अस्ति प्रतियोगिनः अभावात् इत्यस्य प्रतियोगिनः भावस्य, प्रतियोगी यः भवति अभावस्य प्रतियोगी कः भवति? भावः भवति। तस्य ज्ञानं नास्ति चेत् कदाचिदपि अभावस्य ज्ञानं न भवति, अभावस्य निरूपणं कर्तुं न शक्नुमः। तदेव तत्र उक्तं सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावः निरूप्यते इति नियमः अस्ति। सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावः निरूप्यते। सद्भ्याम् इत्यस्य कः अर्थः? इस् इक्वल् टु ज्ञाताभ्याम्। यदि अधिकरणस्य ज्ञानमस्ति चेदेव, प्रतियोगिनः ज्ञानमस्ति चेदेव अभावस्य निरूपणं कर्तुं शक्नुमः। यथा इदानीं घटाभावः इति वदामः। अत्र घटाभावज्ञानं यदा भवति इति चेत् यदि घटस्य ज्ञानं पूर्वमस्ति चेदेव,
तदेव वयं घटाभावः इति निरूपयितुं शक्नुमः। घटस्य ज्ञानमेव नास्ति चेत् तत्र घटाभावः इति निरूपयितुं न शक्नुमः। तथैव इदानीं भूतले घटो नास्ति, भूतले अथवा भूतले घटाभावः इति वक्तव्यं चेत् तत्र अधिकरणस्य ज्ञानम् आवश्यकम्। अधिकरणस्य ज्ञानं विना तत्र अभावस्य निरूपणं कर्तुम् अशक्यं भवति। तथा च सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावः निरूप्यते। सद्भ्यां नाम ज्ञाताभ्यां, तथा च ज्ञाताभ्याम् अधिकरणप्रतियोगिभ्याम् अभावस्य निरूपणं भवति। नाम यदा अधिकरणस्य तथा प्रतियोगिनः ज्ञानं भवति तदैव अभावस्य निरूपणं कर्तुं शक्नुमः। तथा च केवलम् अभावम् अङ्गीकरोमि, भावं नाङ्गीकरोमि इति वक्तुं न शक्नोति। किमर्थमिति चेत् अभावस्य ज्ञानार्थं भावस्य प्रतियोगिनः अथवा अधिकरणस्य प्रतियोगिनः अधिकरणस्य भावस्य प्रतियोगिनः भावस्य ज्ञानम् आवश्यकम्। अथवा ज्ञानं यदा भवति, यदा अस्तित्वम् अस्ति चेदेव ज्ञानं भवति। यस्य कस्यचित् पदार्थस्य अस्तित्वम् अस्ति चेदेव ज्ञानं भवति। अतः भावस्य अस्तित्वम् अङ्गीकरणीयम्। अस्तु, अहं भावम् अङ्गीकरोमि, अभावमेव नाङ्गीकरोमि इति चेत् अनभिपगतौ प्रतीतिविरोधः। अभावं नाङ्गीकरोति चेत् तदा प्रतीतिविरोधः भवति। सर्वत्रापि घटः, घटाभावः, पटाभावः इत्यादिकं तत्र अभावस्य प्रतीतिः भवति। यदि भवान् अभावं नाङ्गीकरोति चेत् तत्र साक्षात् प्रत्यक्षविरोधः। इदानीं तदेव तत्र उक्तं श्रीनिवासतीर्थटीकायां 276 अनुपगताविति प्रतीकग्रहणम्। भावपदार्थम् अङ्गीकृत्य अभावपदार्थानुपगमे अहं भावपदार्थम् अङ्गीकरोमि, अभावपदार्थं नाङ्गीकरोमि इति वदति चेत् यः भूतले घटो नास्ति इति विरोधः स्यात्। अस्माकं साक्षात् प्रत्यक्षं भवति खलु, भूतले घटो नास्ति इति प्रत्यक्षं भवति, तस्य विरोधं स्यात्। अतः भावपदार्थम् अङ्गीकृत्य अभावपदार्थं नाङ्गीकरोमि इत्यपि वक्तुं न शक्नोति। अभावपदार्थम् अङ्गीकृत्य भावपदार्थं नाङ्गीकरोमि इत्यपि वक्तुं न शक्नोति। तत्र पुनः सा वदति अहम् अस्तु, नाम अहं भावपदार्थमपि अङ्गीकरोमि, अभावपदार्थमपि अङ्गीकरोमि, परन्तु परतन्त्रस्य भावरूपेण अभावरूपेण विभागं नाङ्गीकरोमि इति वदति चेत् तदापि प्रतीतिविरोधः। प्रतीतिविरोधः नाम तत्र आगम अन्यत्र उदाहृत आगमविरोधः। तत्र यत् अन्यत्र आगमेषु सर्वत्र अन्यत्र स्पष्टतया निरूपणं कृतमस्ति। अभावः इति परतन्त्रं द्विविधम् अस्ति, भावः अभावः इति तत्र स्पष्टतया निरूपणं कृतमस्ति। अतः यदि भवान् विभागं नाङ्गीकरोति चेत् तस्य आगमस्य विरोधः भवति। तदेव श्रीनिवासतीर्थटीकायां 276 तत्र अन्ते उक्तं भावाभावभेदेन परतन्त्रविभाग अनभिपगमे तु अन्यत्र उदाहरत आगमविरोधः इत्याशयनाः विभागयति। नाम विभागानुपगमे तु प्रतीतिविरोधः इति। अत्रापि भावाभावपदाभ्यामेव विधिनिषेधात्मकत्वं द्वयोः लक्षणं सूचितं भवति। अत्र पूर्वं यथा स्वतन्त्रम् अस्वतन्त्रम् इति तत्र पदेनैव स्वतन्त्रतत्त्वस्य अस्वतन्त्रतत्त्वस्य लक्षणं निरूपितं, तथैव अत्रापि भाव इति पदेनैव अभाव इति पदेनैव तत्र भावत्वस्य अभावत्वस्य लक्षणं निरूपितं भवति। किं तथा च किं लक्षणम् इति चेत् तत्र उक्तं भावाभावपदाभ्यामेव विधिनिषेधात्मकत्वं द्वयोः लक्षणं। विधिनिषेधात्मकत्वं, विधिविषयत्वं भावत्वं, निषेधविषयत्वम् अभावत्वम् इति
भावस्य विधिविषयत्वम् अभावस्य निषेधविषयत्वम् इति लक्षणं सूचितं भवति। तदेव तत्र उक्तम् विधिनिषेधात्मकत्वं नाम अस्तित्व अनस्तित्वात्मकत्वम्। तदेव तत्र उक्तं श्रीनिवासतीर्थटीकायां 277 विधिनिषेधात्मकत्वं नाम किं? विधि नाम अस्तित्वात्मकत्वं, निषेध नाम नास्तित्वात्मकम्। तच्च किं भवति? प्रथमप्रतीतौ यः अस्ति इत्युपलभ्यते सः भावः। तच्च प्रथमप्रतीतौ यः अस्ति इति उपलभ्यते। कश्चित् पदार्थः प्रथमप्रतीतौ अस्ति। यथा उदाहरणार्थम् अग्रे कश्चन पदार्थः अस्ति, घटः अस्ति इति चिन्तयामः। यदा वयं पश्यामः अत्र घटः अस्ति इति अस्माकं भानं भवति, ज्ञानं भवति चेत् सः घटपदार्थः भावपदार्थः। यस्य प्रथमप्रतीतौ नास्ति इति प्रतीयते सः अभावपदार्थः। तच्च प्रथमप्रतीतौ यदा वयं तत्र पश्यामः तत्र घटः नास्ति चेत् अत्र घटः नास्ति इति अस्माकं प्रतीतिः भवति चेत् सः पदार्थः नाम तत्र घटाभावः अस्ति इति अस्माकं ज्ञानं भवति। तत्र अन्यत्र बहुविषयः अस्ति, परन्तु तद् मास्तु। पूर्ववत् विधाग्रहणेन अवान्तरभेदश्च। इदानीं विधाग्रहणेन नाम तत्र प्रकारवचने धाल् इत्युक्तत्वेन, प्रकारवचने धाल् इति प्रत्ययः अस्ति। तत्र प्रकारः इत्यर्थे धाल् इति प्रत्ययः भवति। अत्रापि किमस्ति? द्विविधम् इति धाल् प्रत्ययस्य विधानकरणेन किं ज्ञायते इति चेत् अत्रापि परतन्त्रेष्वपि भावेपि अभावेपि पुनः अवान्तरभेदाः सन्ति इति ज्ञायते। तेन पुनः अग्रे पूर्वापरसदात्वेन त्रिविधो भाव इष्यते इति अभावेपि अवान्तरभेदः यः अस्ति तस्य निरूपणं कुर्वन्ति। अवगतं खलु? आचार्य अस्ति इति प्रतीति विषये भ्रमात्मकज्ञानमपि आगन्तुं शक्नोति खलु आचार्य? शुक्तिरजतौ अस्ति इति वयं अत्र तत्तु तदनन्तरं प्रथमप्रतीतौ अस्ति इति प्रतीतिः भवति, परन्तु तदनन्तरं बाधज्ञानं भवति खलु। किमर्थम् आचार्य? प्रथम किमर्थम्? तदेव तत्र उक्तमस्ति पूर्वम् अन्यत्र, नाम कुत एतद्वैचित्र्यम् इत्युच्यते। नाम प्रथमप्रतीतौ एव भवति खलु, द्वितीयप्रतीतौ तु द्वितीयप्रतीतिः इति नास्ति। यदा सन्निकर्षः जायते तदा किं ज्ञानं भवति तदेव खलु। शुक्त्या द्वितीयप्रतीतौ एव वयं यथार्थज्ञानम् अङ्गीकुर्मः। तथा नास्ति। तत्र अग्रे उक्तमस्ति, तदेव तत्र स्पष्टतया उक्तं, स्वरूपेण हि भावाभावौ विधिनिषेधात्मकौ विधिनिषेधात्मानौ रूपान्तरेण निषेधविधिरूपौ। इदानीं वस्तुतः भावाभाव विधिनिषेधात्मकौ यदा भवति इति चेत् स्वरूपेण भवतः भावाभावौ विधिनिषेधात्मानौ स्वरूपेण भवतः। यदि द्वितीयप्रतीतौ किं भवति? रूपान्तरेण ज्ञानं भवति। तदा किं भवति? निषेधविधिरूपेण अपि प्रतीतिः भवति। रूपान्तरेण यदा अस्माकं ज्ञानं भवति तदा निषेधविधिरूपेण भावाभावयोः ज्ञानं भवति। यदा प्रथमप्रतीतो भवति तदा विधिनिषेधरूपेण भवति।
किमर्थम् चेत् तत्र प्रथमप्रतीतेः सामग्री भिन्ना अस्ति, द्वितीयप्रतीतेः सामग्री भिन्ना अस्ति। तथा च तथा हि प्रतीतिः। तत्र उक्तम् अस्त्यत्र घटः सः न शुक्लः। तथा च अत्र अस्त्यत्र घटः सः न शुक्लः इति। इदं ज्ञानं न प्राथमिकम्। किमर्थमिति चेत् अत्र सः न शुक्लः इति यद् ज्ञानं भवति तत्र तु तत्तु प्राथमिकं ज्ञानं न भवति। किमर्थमिति चेत् तत्र प्रतियोगिज्ञानम् इति पश्यतु अस्त्यत्र घटः स न शुक्लः इति अस्ति ज्ञानम्। इदं ज्ञानं प्राथमिकं ज्ञानम् इति वक्तुं न शक्यते। किमर्थमिति चेत् प्रतियोगिज्ञानम् अपेक्षते खलु अत्र। सः न शुक्लः इति वक्तव्यं चेत् किं न शुक्लः प्रतियोगी घटः। तथा च घटस्य ज्ञानम् अपेक्षते। तदनन्तरं घटज्ञानानन्तरं तदनन्तरं शुक्लज्ञानं शुक्लं नास्ति इति तत्र प्रतीतिः भवति। तथा च प्राथमिकं ज्ञानं नास्ति तत्। किमर्थमिति चेत् प्राथमिकं ज्ञानं तु साक्षादेव भवति। इदानीम् इदं रूपान्तरेण ज्ञानं भवति, तत्र प्रतियोगिपदार्थस्य अपेक्षा भवति प्रतियोगिज्ञानादिविलम्बनात्। एवं नास्त्यत्र घटः इत्यत्र अस्ति घटाभावः इति। तथा च अभावविशेषणकं सत्ताविशेष्यकं ज्ञानमेतत्। तथा च तत्रैव तदर्थमेव उक्तम् इदमपि न प्रथमभावी विशेषणीभूतस्य अभावस्य पूर्वम् अज्ञानात्। नास्त्यत्र घट इति ज्ञाने तु घटाभावस्य विशेषत्वात् तज्ज्ञानस्य च अकरणत्वात् विलम्ब इत्याशः। तच्च विलम्बेन यज्ञानं भवति तस्मिन् ज्ञाने निषेधविधिरूपेण अपि भवितुं शक्नोति। प्राथमिकं यज्ञानं भवति तत्र अन्यस्य कस्यापि अपेक्षा नास्ति इति कृत्वा तत्र साक्षादेव ज्ञानं भवति। तत्र विधिनिषेधरूपेण भवति, नाम अस्ति नास्ति इति रूपेण भवति। तत्र उक्तमस्ति। ಅಂದ್ರೆ ಅಸ್ಥಿ ಅಂದ ತಕ್ಷಣ ಅಲ್ಲಿ ನಮಗೆ ಪ್ರಥಮ ಪ್ರತೀತಿಯಲ್ಲಿ ಇದೆ ಅಂತ ಗೊತ್ತಾಗುತ್ತೆ. ಅದು ವಸ್ತು ಭಾವವಾಗಿರ್ಬೇಕಷ್ಟೇ. ಅಯಥಾರ್ಥನೂ ಇರ್ಬೋದು ಯಥಾರ್ಥನೂ ಇರ್ಬೋದು ಅಂತ ಹೇಳ್ಬೋದಾ? ಹೌದು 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 ಭಾವತ್ವೇನ ತೋರುತ್ತೆ. ಅದು ಭಾವತ್ವೇನ ತೋರುತ್ತೆ. ಭಾವತ್ವೇನ ತೋರಿದ್ದು ಆಮೇಲೆ ಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು ಅಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು. ಸರಿ ಸರಿ. ಪ್ರಥಮ ಪ್ರತೀತಿಯಲ್ಲಿ ಭಾವತ್ವೇನ ತೋರಿದ್ರೆ ಅವಾಗ ಅದು ಭಾವ. ಪ್ರಥಮ ಪ್ರತೀತಿಯಲ್ಲಿ ಅಭಾವತ್ವೇನ ತೋರಿದ್ರೆ ಅದು ಅಭಾವ. ಅದು ಅಭಾವ ಮುಂದೆ ಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು ಅಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು. ಭಾವವು ಕೂಡ ಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು ಅಯಥಾರ್ಥನೂ ಆಗಿರ್ಬೋದು. ಸರಿ ಸರಿ. ದ್ವಿತೀಯ ಪ್ರತೀತಿಗಳಲ್ಲಿ ಏನಾಗುತ್ತೆ? ಹೌದು. द्वितीयादि प्रतीतौ किं भवति? भावरूपेण एव ज्ञानं भवेत्, अभावरूपेण अस्ति इत्येव ज्ञानं भवेत्, नास्ति इत्येव ज्ञानं भवेत् इति नास्ति द्वितीयादि प्रतीतौ। किमर्थं? प्रतियोगिनादिना अपेक्षया तत्र कथमपि व्यत्यासेनापि भवितुं शक्नोति। नास्त्यत्र घटः इति साक्षात् तत्र नास्त्यत्र घटः इति साक्षात् तत्र ज्ञानं यदा भवति तदा निषेधविधिरूपमपि भवति। नास्ति इति निषेधः अस्ति। पश्यतु, ನಿಷೇಧವಿಧಿರೂಪಣ अपि ಆಮೇಲೆ ಈ ಅಸ್ವತಂತ್ರದಲ್ಲಿ ಲಕ್ಷ್ಮಿ ಬರ್ಬೇಕಿದ್ರೆ ಅಲ್ಲಿ ಸ್ವತಂತ್ರದಲ್ಲಿ ಅಭಾವ ಇರ್ಲಿಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ, ಯಾಕಂದ್ರೆ ಭಗವಂತ ಸರ್ವತ್ರ ವ್ಯಾಪ್ತ. ಬಟ್ ಅಸ್ವತಂತ್ರದಲ್ಲಿ ಲಕ್ಷ್ಮಿ ಬಂದ್ರೆ ಅಲ್ಲಿ ಅಭಾವ ಬರ್ಬೋದು ಅಂತನಾ, ಅಥವಾ ಅದು ಬೇರೆ ಕೆಟಗರಿ ಅಲ್ವಾ? ಅದು ಅಭಾವ ಬರೋದಿಲ್ಲ ಅಲ್ಲಿ. ಬೇರೆ ಭಾವದಲ್ಲೇ ಸೇರ್ತಾವ. ಸರಿ. अस्तु तर्हि नित्यपाठस्य समाप्तिं कुर्मः। नमस्ते आचार्य।